नारायणीयम् 62வது दशकम् इन्दिरयागम् कदाचित् गोपालान् विहितमकसंभारविभवान् निरीक्ष्य त्वं सौरे मघवमदमुद्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छ को वायं जनक भवतामुद्यम इति बभाषे नन्दस्वां सुतननु विधेयो मघवतो मको वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवा हि पशवः इति श्रुत्वा वाचं पितुरयि भवानाः सरसं दिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिम् इन्द्राय ददते इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽभ्युत्कृष्टा ननु धरणि देवा क्षितितले ततस्तेऽप्याराध्या इति जगदि तत्त्वं निजजनान् भगवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः विजेन्द्रानर्क्षन्तो बलिमददुरुच्चैक्षितिभृते व्यदुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः वमादशैलात्मा बलिमखिलमाभीरपुरतः अवोचश्चैवं तान् किमिह विततं मे निगदितं गिरीन्द्रो नन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ताः जहृषुरखिला गोकुलजुषः परिप्रीतायाताः खलु भवतु पेता व्रजजुषो व्रजं यावत्तावन् निधमकविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसा क्रान्तहृदयोः न सेहे देवेन्द्रः त्वदुपरचितात्मो न तिरपि मनुष्यत्वं यातो मधुभिदपि देवेष्वविनयं विदत्ते चेन्नष्ट त्रिदशसदसां कोऽपि महिमा ततश्च त्वं शिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिलमदवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिण्वन् विभ्राणः कुलिसमयमभ्रे भगमनः प्रदस्तेन्यैरन्तर्दहन मरुदाद्यैर्विहसितो भवन्मायानैव त्रिभुवनपते मोहयति कं सुरेन्द्र क्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहादीश प्रणुदमुरवैरिन्मम गदान् गुरुवायुरप्पा चरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।